योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः प्रातस्मरणीयाः अस्माकं सर्वेषां समाराधकाः अस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेऽपि नैष्ठिकाः सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य परमया करुणया विभोरवात्सल्येन च अद्य पुनरेकवारं परमपावनेऽस्मिन् आश्विनमासे शुक्लपक्षे तृतीयायां भौमवासरे एतदनुसारम् अक्टोबर् मासस्य 17 दिनाङ्के त्रयोविंशति-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवत्सुविराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं स्वजीवनं धन्यं कर्तुं विवेकचूडामणिं सेवयामः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। ब्रह्मणः किं स्वरूपम् इत्यस्मिन् सन्दर्भे विविधानि विशेषणानि यानि प्रदत्तानि सन्ति तेषां विशेषणानां वयं परिचयं प्राप्नुमः। अत्र शब्दब्रह्मणः उपासनया एव परब्रह्मणः परिचयं प्राप्तुं शक्यते इति अस्माभिः ज्ञातम्। परिचयेन विना प्रीतिर्न भवति इत्यस्मिन् सन्दर्भे शब्दानां परिचयेन परब्रह्मणि प्रीतिः भवति इति अत्र कथनस्य बीजं कथनस्य तात्पर्यम्। अतः परं ब्रह्म सदद्वितीयं विशुद्धविज्ञानघनं निरञ्जनं प्रशान्तमाद्यन्तविहीनमक्रियं निरन्तरानन्दरसस्वरूपम् निरस्तमायाकृतसर्वभेदं नित्यं सुखं निष्कलमप्रमेयम् अरूपमव्यक्तमनाख्यमव्ययं ज्योतिस्वयं किञ्चिदिदं चकास्ति। अत्र चकास्ति इति क्रियापदमस्ति। द्वाभ्यां श्लोकाभ्याम् अस्माभिः तद् ज्ञेयमस्ति यद् ब्रह्मणः किं स्वरूपं ब्रह्मणः कानि विशेषणानि कैः शब्दैः ब्रह्मतत्त्वं ज्ञातुं शक्यते इति भगवत्पादानां वचनमस्ति इति कृत्वा अत्र द्वयोः श्लोकयोः एव ब्रह्मणः विशेषणानि प्रदत्तानि सन्ति। तर्हि अत्र चकास्ति इति क्रियापदं प्रकटयति। चकास्ति इत्यस्य अर्थः भवति प्रकटयति। एतैः विशेषणैः ब्रह्मतत्त्वं प्रकटितं भवति व्यक्तं भवति तस्य परिचयः भवति। प्रथमं विशेषणम् अस्माभिः ज्ञातं परं, द्वितीयं विशेषणं सत्, तृतीयं विशेषणम् अद्वितीयं, चतुर्थं विशेषणं विशुद्धं, पंचमं तत्त्वं विज्ञानघनं, षष्ठं विशेषणं निरञ्जनं, सप्तमं विशेषणं प्रशान्तम्, अष्टमं विशेषणम् आद्यन्तविहीनं, नवमं विशेषणमस्ति अक्रियम्। अक्रियं यावदस्माभिः ज्ञातं यत् सः किमपि न करोति तथापि तस्य प्रेरणया एव सर्वं भवति। अतः अक्रियं न किमपि करोति
न कर्म लिप्यते नरैः तत्तत्त्वं कदापि कर्मणि लिप्तं न भवति। न मां कर्माणि लिम्पन्ति न मे कर्म फले स्पृहा। परमात्मा वदति न मां कर्माणि लिम्पन्ति न मे कर्म फले स्पृहा। कर्माणि मां न लिम्पन्ति एवं च कर्मणः यत् फलमस्ति तस्मिन् फले मम स्पृहा नास्ति। जीवात्मा परमात्मनोः अयमेव भेदः। जीवात्मनः स्वभावः अस्ति कर्मफले स्पृहा अस्ति, कर्मणि स्पृहा नास्ति, कर्मफले स्पृहा अस्ति। परमात्मा कथयति मम कर्मणि अपि स्पृहा नास्ति, कर्मफले अपि स्पृहा नास्ति इति कृत्वा सः अक्रियः अस्ति। तत्पूर्णं ब्रह्म अस्ति, इच्छारहितः अस्ति इति कृत्वा कर्म न करोति। कर्म कुत्र भवति? यत्र काचित् इच्छा भवति। यावद् इच्छा अस्ति तावत् कर्म अस्ति। इच्छायाः परिसमाप्तिः भवति चेत् कर्मणः अपि परिसमाप्तिः भवति। ईश्वरः नेच्छति, तस्य एका एव इच्छा वर्तते। का इच्छा अस्ति? एकोऽहं बहुस्यां प्रजायै। यदा यदा सः एकाकी न रमते तदा बहुविधत्वं रूपं प्राप्तुं यत्नशीलः सः भवति। तदानीं तस्य काचित् इच्छा अस्ति। इयम् एका एव इच्छा। तदपि उपनिषत्सु अनेन वाक्येन सा इच्छा प्रतिपादिता वर्तते, यदेकोऽहं बहुस्यां प्रजायै। नान्यथा अत्र ब्रह्मणः यानि विशेषणानि प्रदत्तानि सन्ति तेषु विशेषणेषु इदमपि एकं विशेषणं यत् स तद्ब्रह्मतत्त्वम् अक्रियमस्ति। अर्थात् तत्र क्रिया नास्ति। क्रिया कदा न भवति? यदा इच्छा न भवति। इच्छा नास्ति इति कृत्वा सः अक्रियः वा तत्तत्त्वम् अक्रियम् अस्ति। तदनन्तरम् अग्रिमं विशेषणमस्ति निरन्तरानन्दरसस्वरूपम्। बहु महत्त्वपूर्णम् इदं विशेषणं वर्तते। उत्तरोत्तरं बलीयः क्रमेण यानि विशेषणानि प्रदत्तानि सन्ति। कस्य विशेषणस्य अधिकतया महिमा गानं कर्तव्यं तद् न जाने, किन्तु विशेषणानि उत्तमानि सन्ति। यतैः विशेषणैः तत्स्वरूपं ज्ञातुं शक्यते इति कृत्वा निरन्तरानन्दरसस्वरूपम् वक्तुम् इदं वाक्यं बहु सरलम् अस्ति, किन्तु जीवात्मनः कृते इदं वाक्यम् आचरणं कर्तुं बहु क्लिष्टम् अस्ति। वयमपि आनन्दे भवामः, किन्तु प्रतिक्षणम् आनन्दे न भवामः। भवामः चेत् परमात्मनः इयं विशिष्टा कृपा अस्ति। नान्यथा प्रतिक्षणं वर्धमानः, प्रतिक्षणं वर्धमानः आनन्दः प्रतिक्षणं वर्धमानः इति उक्तं वर्तते। तर्हि अत्र उक्तं निरन्तरं, नैरन्तर्येण सातत्येन सततम् आनन्दरसस्वरूपम् अयम् ईश्वरः इदं ब्रह्मतत्त्वं शाश्वत आनन्दस्वरूपमस्ति। परमात्मा सुखस्वरूपः अस्ति इति न, किन्तु परमात्मा परमानन्दस्वरूपः अस्ति। सुखं कदाचित् दुःखे परिणतं भवति, किन्तु आनन्दस्य परिणतिः न भवति। आनन्दः आनन्दः एव भवति। विद्वांसः कथयन्ति, कोशकाराः कथयन्ति यत् आनन्दशब्दस्य विपरीतशब्दः नास्ति। नान्यथा प्रायः सर्वेषामपि शब्दानां केचन विपरीतशब्दाः भवन्ति। यथा सुखमस्ति चेत् दुःखमस्ति, रागः अस्ति चेत् द्वेषः अस्ति, धर्मः अस्ति चेत् अधर्मः अस्ति। तद्वत् किन्तु आनन्दः अस्ति चेत् तस्य विपरीतं स्वरूपं नास्ति। तादृशः आनन्दशब्दः अस्ति इति कृत्वा अस्माकं शास्त्रपरम्परायां परमात्मनः यत् स्वरूपं वर्णितं तत्र एकं स्वरूपम् अस्ति, स आनन्दस्वरूपः अस्ति। किन्तु अत्र उक्तं निरन्तरानन्दस्वरूपः, नैरन्तर्येण सः सदानन्दः अस्ति। ईश्वरः सदानन्दः अस्ति, सदा सर्वदा आनन्दे भवति। वयमपि आनन्दे भवामः, किन्तु सदा सर्वदा न भवामः। अस्माकम् आनन्दः गुप्तानन्दः भवति, कदाचित् कदाचित् प्रकटितः भवति, नान्यथा प्रायः सः लुप्तः भवति वा गुप्तः भवति। किन्तु अनुकम्पया विभोः कृपा प्रसादेन कदाचित् कदाचित् अयं प्रकटितः भवति, नान्यथा तर्हि निरन्तरानन्दरसस्वरूपम्। अत्र द्वौ शब्दौ महत्त्वपूर्णम्। आनन्दशब्दः अपि महत्त्वपूर्णः, रसशब्दः अपि महत्त्वपूर्णः। कारणम् उपनिषदः इदं वचनमस्ति, रसो वै सः, सः रसेश्वरः अस्ति, सः रासेश्वरः अस्ति। रसस्येव यदा विस्तारः भवति तदानीं रासः भवति। भगवत्याः पराम्बायाः इदानीं इमे उत्सवदिवसाः सन्ति, नवरात्रमहोत्सवः इदानीं चलति।
तृतीयं नवरात्रमस्ति। नवरात्र महोत्सवः तादृशः यत्र रासक्रीडा भवति। तत्र रासक्रीडा नाम रासशब्दस्य कः अर्थः? रसस्य विस्तारः रासः। तर्हि रस्यते आस्वाद्यते इति रसः तत्स्वरूपमस्ति। अर्थात भगवत्तत्त्वं दृष्ट्वा ब्रह्मतत्त्वं दृष्ट्वा भगवन्तं विलोक्य यदि प्रथमतया अस्माकं हृदि कश्चित् शब्दः प्रस्फुटितः भवति चेत् सः शब्दः अस्ति आनन्दः, द्वितीयः शब्दः अस्ति रसः। यथा जीवात्मा शान्तिम् इच्छति, आनन्दं च इच्छति, तद्वत् परमात्मा परब्रह्म स्वरूपं यदस्ति तत् परब्रह्म स्वरूपं यदस्ति तस्य परिचयः यदि द्वाभ्यां शब्दाभ्यां यदि तत् स्वरूपं देयमस्ति। भवतु अत्र तु बहूनि विशेषणानि सन्ति, किन्तु एतेषु विशेषणेषु चयनं कृत्वा यदि एकं वा द्वयं विशेषणं देयमस्ति चेत् एकं विशेषणमस्ति आनन्दस्वरूपः एवं च रसस्वरूपः। एतद्द्वयं दातुं शक्यते। अन्यानि विशेषणानि सर्वाण्यपि पूरकाणि सन्ति। एतयोः द्वयोः विशेषण एतद्द्वयं विशेषणमपि पुनः एकस्मिन् विशेषणे स्थापितं निरन्तरानन्दरसस्वरूपम्। अतः रसशब्दः अपि महत्वपूर्णः अस्ति, अस्माकं भारतीयपरम्परायां वर्तते। आनन्दस्वरूपः अपि आनन्दशब्दः अपि अस्माकं वैशिष्ट्यमस्ति परम्परायाः। अर्थात् शरीरेण आनन्दप्राप्तिः न भवति, सुखप्राप्तिः भवति। मनसः अपि आनन्दप्राप्तिः न भवति, सुखप्राप्तिः भवति। बुद्ध्याः अपि आनन्दप्राप्तिः न भवति, सुखप्राप्तिः भवति। अस्माभिः यत् सुखम् अनुभूयते अर्थात् बुद्ध्याः काचित् दशा अवस्था अस्ति, मनसः काचित् दशा अवस्था अस्ति, शरीरस्य काचित् दशा अवस्था अस्ति, किन्तु आत्मनः प्रसन्नता या अस्ति सा प्रसन्नता नाम आनन्दः। एवं च हृदयस्य द्रवत्वं भवति। यदा हृदयं द्रवितं भवति तदानीम् अयं रसः जागृतः, प्रस्फुटितः, आविर्भूतः इति वक्तुं शक्यते। तर्हि अत्र उक्तम् इदं तत्त्वम्, इदं ब्रह्मस्वरूपम्, इदं ब्रह्मतत्त्वं यदि ज्ञेयमस्ति चेत् तत्त्वमस्ति आनन्दस्वरूपम्। कश्चित् साधकः समाधि अवस्थायां भवति एवं च आत्मनः अवस्थां प्राप्नोति चेदेव इमाम् अनुभूतिं कर्तुं शक्नोति। श्रीमद्भगवद्गीतायाम् एकः श्लोकः अस्ति, इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः, मनसस्तु परा बुद्धिः, यो बुद्धे परतस्तु सः। उत्तरोत्तरं बलीयः। इन्द्रियाणि श्रेष्ठानि सन्ति, किन्तु इन्द्रियेभ्यः अपि उपरि किमपि अस्ति चेत् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः। मनः श्रेष्ठमस्ति इन्द्रियेभ्यः, मनसः अपि श्रेष्ठा अस्ति बुद्धिः। एवं च बुद्ध्याः अपि श्रेष्ठः अस्ति आत्मा, आत्मनः अपि श्रेष्ठः अस्ति परमात्मा। कारणं सः सदा सर्वदा आनन्दस्वरूपः। अस्माकमपि आत्मा सदा सर्वदा आनन्दस्वरूपः अस्ति, किन्तु अयम् आत्मा कदाचित् गुप्तानन्दः भवति, लुप्तानन्दः भवति, सः सदानन्दः अस्ति। अतः अत्र उक्तं निरन्तरानन्दरसस्वरूपम्। जन्माद्यस्य यतः ब्रह्मसूत्रस्यापि इदं सूत्रमस्ति, द्वितीयं सूत्रं जन्माद्यस्य यतः अथातो ब्रह्म जिज्ञासा इति प्रथमं सूत्रं। जन्माद्यस्य यतः श्रीमद्भागवत महापुराणस्यापि अयं प्रथमः श्लोकः। जन्मनः आरभ्य एव श्रीकृष्णः यथा मातरं पितरं त्यक्त्वा मथुरां त्यक्त्वा जननीं त्यक्त्वा यदा सः वृन्दावनं गच्छति तस्मिन् समयेपि सः आनन्दस्वरूपे एव वर्तते। बहु क्लिष्टमस्ति इदं। श्रीकृष्णस्य विषादयोगः बहु गभीरः, जटिलः अस्ति, गम्भीरः अस्ति। अस्माभिः तस्मिन् विषये विचारः न कृतः। अर्जुन विषादयोगे विचारः कृतः, किन्तु श्रीकृष्ण विषादयोगे विचारः न कृतः। श्रीकृष्णेन कदापि विषादः न सम्प्राप्तः इति न, किन्तु प्राप्तस्य विषादस्य प्रतीतिः न कारिता, एतदस्ति महत्त्वपूर्णम्। तर्हि सः सदा सर्वदा आनन्दरसस्वरूपः अस्ति। तत्तत्त्वं नैरन्तर्येण आनन्दरसस्वरूपे एव स्थितमस्ति। एतदस्ति वैशिष्ट्यम् अस्माकं परब्रह्मणः। यस्य परब्रह्मणः वयम् उपासनां कुर्मः तत् परब्रह्म तत्त्वं कीदृशं? सदा सर्वदा आनन्दस्वरूपे स्थितमस्ति, सदा सर्वदा रसस्वरूपे स्थितमस्ति, सदा सर्वदा रासस्वरूपे स्थितमस्ति इति कृत्वा सः रसराजः अस्ति।
रसानां राजा इति रसराज, सः रसराजः अस्ति। नान्यथा भगवतः श्रीकृष्णस्य जीवने अपि विविधाः रसाः समये समये समागताः सन्ति। शृङ्गारः, ब्रजसुन्दरी विहरणे, हास्यं च चौरे, तथा कारुण्यं मथुरा प्रयाण समये, गोवर्धने चाद्भुतः, रौद्रः कंसवधे च भीष्म सविदे वीरः, भयं चोरगे बीभत्सः, बककोटर प्रतिहते, शान्तः प्रभासे स्थितः। एवं प्रकारेण भगवता श्रीकृष्णस्य जीवने कदा कदा कस्यां कस्यां लीलायां कः कः रसः आगतः, येषां रसानां चर्चा अस्माकं संस्कृतवाङ्मये संस्कृतसाहित्ये च कृता वर्तते। शृङ्गार, हास्य, करुण, रौद्रवीर भयानकाः, बीभत्सोद्भुतमित्यष्टौ, शान्तोऽपि नवमो रसः। एते सर्वेपि रसाः सन्ति, किन्तु एतेषां सर्वेषामपि रसानां समये समये आस्वादनं भगवता श्रीकृष्णेनापि स्वजीवने कृतं वर्तते। तर्हि अस्माकं तु का कथा? किन्तु ततोपरि एकः रसः अस्ति, नित्यरसः। यः रसः अस्ति आनन्दरसः, रासरसः। परमात्मा यदा पूर्णरूपेण प्रसन्नः भवति तदानीं रासलीलायाः सुखं यच्छति इति अस्माभिः शास्त्रेषु पठितं वर्तते। भगवतः शङ्करस्य कृपाप्रसादेन भक्तप्रवरः नरसिंहमेहता भक्तः अयं रासलीला सुखं प्राप्तवान्। तर्हि रासस्य सुखं तदानीम् अनुभूयते। भगवान् शङ्करः प्रसन्नः भवति चेत् रासलीला सुखं यच्छति। रासलीलायाः सुखं रासलीला सुखम्। तर्हि अत्र उक्तं निरन्तरानन्दरसस्वरूपम्। कीदृशम् अस्माकं स्वरूपम् अस्ति? अस्माभिस्तु श्रुतमस्ति इदं वाक्यं यत् भारतीयपरम्परायाम् एकः श्रीकृष्णः एव तादृशः देवः अस्ति, सः नृत्यं देवः अस्ति, अर्थात् नृत्यं करोति। अन्येषु धर्मेषु विश्वस्मिन् यावन्तः धर्माः सन्ति, विश्वस्य 11 वा 12 धर्माः सन्ति, प्रबलाः प्रमुखाः धर्माः, किन्तु तेषु धर्मेषु एकस्मिन् सनातन धर्मे एव देवानां सृष्टिः तादृशी वर्तते यस्यां सृष्टौ देवाः नृत्यन्ति। एतेषु दिवसेषु महाकाली, महालक्ष्मी, महासरस्वती रूपेण भगवती पराम्बा रासलीलां करोति, कारयति। भगवान् श्रीकृष्णः अपि रासलीलां करोति, कारयति, सुखं यच्छति, ददाति। भगवान् शङ्करः अपि यदा प्रसन्नः भवति चेत् ताण्डवं करोति, नृत्यति। तर्हि प्रसन्नतायाः अभिव्यक्तिः ताण्डवेन, रासेन, अनया लीलया च तत्सुखं प्रकटितं भवति। तर्हि प्रसन्नतायाः इदमेकं चिह्नम् अस्ति। तर्हि परमात्मा अपि स्वप्रसन्नता, स्व आनन्दसुखं, सरससुखं रासेन यच्छति, प्रदर्शयति, ताण्डवेन प्रयच्छति, प्रदर्शयति। यद् अयं भावः अस्ति प्रसन्नतायाः, तद्वद् मनुष्यस्यापि तादृशः स्वभावः अस्ति। कदाचित् कदाचित् सः अतिमात्रायां प्रसन्नः भवति चेत् सः नृत्यति। तर्हि नर्तनम् इति अस्माकं भारतीयपरम्परायाम् एकं तादृशम् अस्ति येन आनन्दरसस्य अभिव्यक्तिः भवति इति एकं चिह्नं दर्शितं वर्तते। भगवता शङ्करेणापि ताण्डवेन तत् प्रकटितं, भगवता श्रीकृष्णेनापि रासलीलया तत् प्रकटितम्। एवं च भगवती पराम्बा अपि इदानीम् एतेषु दिवसेषु रासलीलामाध्यमेनैव प्रतिपादयति, प्रकटयति, तत्स्वरूपं प्रकटयति। किन्तु एतत् स्वरूपं नित्यम् अस्ति। अस्माभिः एतेषु दिवसेषु अनुभूतिः क्रियते। एतेषु दिवसेषु नाम नवरात्रमहोत्सवेषु वा नवरात्रमहोत्सवपर्वणि अस्माभिः अनुभूतिः क्रियते। नान्यथा सा पराम्बा, सा भगवती तु सदा सर्वदा प्रसन्नमुद्रायां भवति। कारणं निरन्तरानन्दरस स्वरूपम् इति उक्तं वर्तते। परब्रह्मणः स्वरूपं तादृशमस्ति। नैरन्तर्येण अहर्निशं सततं सृष्टेः उत्पत्तिकालः भवति, सृष्टेः पालनात्मकः कालः भवति वा सृष्टेः संहारात्मकः कालः भवति, यः कोऽपि कालः भवति, किन्तु तेषु सर्वेषु कालेषु सत्युगं भवति, त्रेतायुगं भवति, द्वापरयुगं भवति, कलियुगं भवति, कलियुगस्य चतुर्थं चरणं भवति, यत्किमपि भवतु, यः कोऽपि कालः भवतु, सः सदा सर्वदा निरन्तरानन्दरसस्वरूपे एव अस्ति इति एतदेकं बहु महत्वपूर्णं विशेषणं परब्रह्मणः प्रतिपादितं वर्तते। अग्रिमं विशेषणमस्ति निरस्तमाया कृतसर्वभेदम्।
यथा विष्णुर्दिव्य सहस्रनाम स्तोत्रे परमात्मनः विशेषणानि सन्ति, नामानि सन्ति, किन्तु तत्र एकमेव नाम अस्ति, अन्यानि सर्वाण्यपि विशेषणानि सन्ति। ललिता सहस्रनाम स्तोत्रमस्ति, गोपाल सहस्रनाम स्तोत्रमस्ति, गणेश सहस्रनाम स्तोत्रमस्ति, सूर्य सहस्रनाम स्तोत्रमस्ति, श्री पुरुषोत्तम सहस्रनाम स्तोत्रमस्ति। यानि यानि सहस्र स्तोत्रनामानि सन्ति तेषु सर्वेषु नामसु एकमेव विशेष्यं भवति, अन्यानि सर्वाण्यपि विशेषणानि भवन्ति। तद्वत् अत्र इमानि सर्वाण्यपि विशेषणानि सन्ति। विशेष्यं तु एकमेव अस्ति, ब्रह्म इति एकं विशेष्यं। तद्ब्रह्म तत्त्वं कीदृशं तत् प्रतिपादयितुं यानि यानि नामानि प्रदत्तानि सन्ति तानि सर्वाण्यपि नामानि विशेषणानि सन्ति इति अस्माभिः विशेषतया अवगन्तव्यमस्ति। निरस्तमायाकृत सर्वभेदम्। तर्हि माया केन रचिता तेनैव रचिता, किन्तु तथापि तत्तत्त्वं मायायां लिप्तं नास्ति। निरस्तमाया, मायायाः निरस्तीकरणं कृतम्, अर्थात् पराजयः पराभवः कृतः। भगवता इयं माया सृष्टा सर्जिता, तथापि सः मायायां लिप्तः नास्ति इति कृत्वा सः मायाधीशः अस्ति। एवं च जीवात्मनाम् उत्पत्तिः अपि परमात्मना कृता, किन्तु एते सर्वेपि जीवाः मायाधीनाः सन्ति, सः मायाधीशः अस्ति। अतः निरस्तमाया कृत सर्वभेदम् इति उक्तम्। माया अर्थात् सत्यस्य अज्ञानम्। पूर्णं सत्यं येन कारणेन वयं ज्ञातुं न प्रभवामः तत्तत्त्वं माया अस्ति। माया शब्दस्य विविधाः अर्थाः कृताः सन्ति। अविद्या, अज्ञानम्, आवरणम्, एवं प्रकारेण मायायाः स्वरूपं प्रतिपादितं वर्तते। दार्शनिक सिद्धान्तः अस्ति। दर्शन परम्परायां चत्वारः शब्दाः महत्त्वपूर्णाः सन्ति। तत्रापि एकः शब्दः अस्ति ब्रह्म, द्वितीयः शब्दः अस्ति माया, तृतीयः शब्दः अस्ति जीवः, चतुर्थः शब्दः अस्ति जगत्। एतेषु चतुर्षु शब्देषु वेदांत दर्शनम् आगच्छति। अतः अत्र मायायाः अपि चर्चा कृता वर्तते, एवं च ब्रह्मणः अपि चर्चा कृता अस्ति। कारणं वेदान्तस्यापि प्रतिपाद्य विषयः अस्ति ब्रह्मस्वरूपं किं, मायास्वरूपं किं, जीवस्य स्वरूपं किं, जगतः स्वरूपं किं। चतुर्णां स्वरूपज्ञानं भवति चेत् पूर्णं ज्ञातम् अस्माभिः। भगवत्पादाः कथयन्ति चतुर्षु अपि यदि कस्यचित् एकस्य पूर्णः परिचयः भवति चेदपि पूर्णं भवति। तत् एकं नाम ब्रह्मतत्त्वम्। ब्रह्मतत्त्वस्य परिचयः भवति, कारणम् एकेन विज्ञातेन सर्वं विज्ञातं भवति। यदि एकं परमतत्त्वं ज्ञास्यामः चेत् अन्यत् सर्वं स्वयमेव ज्ञातं भविष्यति। कारणं यदि सः इच्छति तत्तत्त्वम् इच्छति यद् अयं सर्वं जानीयात् इति यदि सः इच्छति चेदेव वयं ज्ञातुं प्रभवामः। यमेवैष वृणुते स तेन लभ्यः। उपनिषदां कानिचन वचनानि तादृशानि सन्ति यानि अस्माभिः नैरन्तर्येण स्मर्तव्यानि सन्ति। वारं वारं तेषां वचनानामेव दृढीकरणं कर्तव्यमस्ति। तर्हि अत्र उक्तं सत्यस्य अज्ञानम् अर्थात् माया, येन कारणेन पूर्णं सत्यं ज्ञातुं वयं न प्रभवामः। पूर्णं सत्यं ज्ञातुं मध्ये यद् आवरणम् आगच्छति तद् आवरणं नाम माया। ईश्वरस्य साक्षात्कारं कर्तुं संसारस्य यद् आवरणं परमात्मना स्थापितम् इति कृत्वा अयं संसारः एका माया इति उक्तम्। पूर्णं तत्त्वं ज्ञातुं यत् तत्त्वं बाधकं भवति, वारयति। भगवता भगवद्गीतायामपि उक्तं वर्तते, यदि भवन्तः मां प्राप्तुम् इच्छन्ति चेत् मायां तीर्त्वा आगच्छन्तु इति भगवद्गीतायां प्रोक्तं वर्तते। मामेव ते प्रपद्यन्ते मायामेतां तरन्ति ते। मायामेतां तरन्ति, ये मायां तरन्ति ते मां प्राप्नुवन्ति। अतः जीवात्म परमात्मनोः मध्ये यदि किमपि आवरणम् एकम् अस्ति चेत् तत् तत्त्वम् आवरणतत्त्वम् अस्ति मायातत्त्वम्। तेन एकेन तत्त्वेन तत् परमं तत्त्वं ज्ञातुं न शक्यते। यदि इदं मायातत्त्वम् अपावृतं भवति, निर्गच्छति,
चेत् तत्तत्त्वं ज्ञातुं शक्यते। अतः अत्र प्रोक्तं निरस्तमाया कृतसर्वभेदम्। मायया एव भ्रान्तिः समुत्पन्ना भवति। माया नाम भ्रान्तिः, माया नाम मिथ्याज्ञानं, माया नाम अविद्या, माया नाम अज्ञानं, माया नाम आवरणं, माया नाम वासना। एवं प्रकारेण विविधानि स्वरूपाणि तत्र प्रदर्शितानि सन्ति मायायाः। तर्हि मायायाः निवारणं कर्तव्यं चेदपि तस्यैव अनुकम्पा आवश्यकी वर्तते। यावत् कालपर्यन्तं तद् न भवति तावत् कालपर्यन्तम् इदं भवितुं नार्हति। अतः परमात्मनः कृपाप्रसादेन मायायाः नाशः कर्तव्यः भवति। एवञ्च परमात्मा यदा यदा भूतलम् आगच्छति तदा तदा आदौ माया आगच्छति। भगवान् श्रीकृष्णः अपि यदा अवतरितः तत्पूर्वं योगमाया अवतरिता। कारणम् ईश्वरः जानाति भूतलं गत्वा मया यानि कार्याणि साधनीयानि सन्ति तानि सर्वाण्यपि कार्याणि मायया एव साधयितुं शक्यन्ते, अन्यथा तत्र शक्यता नास्ति इति कृत्वा योगमाया आगता। भगवान् श्रीकृष्णः यदा भूतलम् आगच्छति सर्वादौ कस्याः वधं करोति? पूतनायाः। तद्वत् भगवान् श्रीरामः भूतलम् आगच्छति सर्वादौ कस्याः वधं करोति? ताडकायाः। तर्हि आदौ एव ते भगवान् श्रीकृष्णः अपि कथयति, रामः अपि कथयति, तौ कथयतः रामः अपि कथयति यदि तत्त्वं साधनीयमस्ति चेत् माया निवारणं कर्तव्यं भवति इति कृत्वा आदौ ताडकावधः, आदौ पूतनावधः, तदनन्तरं सर्वेषां वधं कृत्वा परमं तत्त्वं किमस्ति तद् दर्शितं वर्तते। अतः अत्र अस्माभिः इदं ज्ञेयमस्ति यद् या भ्रान्तिः अस्ति, यद् अज्ञानमस्ति, यद् मिथ्याज्ञानमस्ति, एते सर्वेपि मायारचितभेदाः सन्ति। मायायाः एकम् आवरणमस्ति। इदम् एकम् आवरणं यदि सहजतया दूरं कर्तुं शक्यते चेत् अग्रे एव परब्रह्मस्वरूपं तत् स्थितमेव अस्ति। तदर्थम् अस्माभिः अधिकः यत्नः कर्तव्यः नास्ति। किन्तु एकम् एव जगत् अस्ति, किन्तु एकस्मिन् जगति अनेकानि रूपाणि अस्माभिः यानि अवलोक्यन्ते तानि अनेकानि रूपाणि कया माध्यमेन अवलोक्यन्ते? तर्हि तत्र कारणमस्ति माया। यानि विविधानि नामानि सन्ति, विविधाः शब्दाः सन्ति, विविधानि रूपाणि सन्ति, तर्हि तत् मायास्वरूपम् अस्ति। जगत् एकम्, जगत् एकम्, एतस्य एकस्य जगतः स्रष्टा एकः। तथापि अत्र यद् वैविध्यं दृश्यते, विविधता तु अस्ति, किन्तु नामान्तरेण अस्माभिः यद् उच्यते, यद् इदम् एतदस्ति, इदम् एतदस्ति, इदम् एतदस्ति, तद् मायास्वरूपेण अस्माभिः उच्यते। बहवः जनाः अत्र समुपस्थिताः सन्ति, भवन्तः शृण्वन्ति। अस्माभिः उच्यते किम् उच्यते? यद् अत्र अयं जनः अपि अस्ति, अयं जनः अपि अस्ति, अयं जनः अस्ति। कारणं विविधानि नामानि सन्ति सर्वेषां। तर्हि नाम्नाम् उच्चारणपूर्वकम् अस्माभिः परिचयः दीयते, किन्तु तत् वास्तविकं नास्ति। अत्र यावन्तः जनाः उपस्थिताः सन्ति तेषु सर्वेषु जनेषु एकं तत्त्वं समानरूपेण अस्ति चेत् तस्यैव तत्त्वस्य परिचयः देयः भवति। अस्माभिः मायायाः आवरणम् अनुभूयते इति कृत्वा विविधतया परिचयप्रदानं क्रियते। इदमस्ति मायास्वरूपम्। परब्रह्म तत्त्वं कीदृशमस्ति? तर्हि निरस्तमाया कृतसर्वभेदम्। यद् भेदात्मकं जगत् दृश्यते तत्र भेदात्मिका दृष्टिः यस्मिन् नास्ति तत् तत्त्वमस्ति ब्रह्मतत्त्वम्। मायायाः दूरीकरणं भवति। दूरीकरणम् इति च्वी प्रयोगः अस्ति। तर्हि मायायाः दूरीकरणं भवति चेदेव ब्रह्मतत्त्वं किमस्ति इति ज्ञातुं शक्यते। सत्यस्य पूर्णं ज्ञानं तदानीमेव भवति यदा माया निवृत्ता भवति। माया निवृत्ता भवति चेत् पूर्णं सत्यं ज्ञातुं शक्यते। तावत् कालपर्यन्तम् अर्धसत्यम् असत्यम् इत्यनयोः परिचयः भवति, किन्तु माया निवारणं भवति चेत् पूर्णं सत्यं ज्ञातुं शक्यते।
अतः अज्ञान कारणेन यासां भ्रांतीनां येषां भ्रमाणां उत्पत्तिः भवति तस्य कारणभूता वर्तते माया। एकम अज्ञानम, किंतु एकेन अज्ञानेन विविधानां भ्रांतीनां उत्पत्तिः भवति। तस्याः उत्पत्तेः कारणं किम्? तस्याः उत्पत्तेः कारणमस्ति माया इति अत्र प्रोक्तम्। मायायाः परिचयं दत्त्वा कथयति इदं ब्रह्म तत्त्वं माया भेदकृत्, माया सर्वभेदं निरस्तं करोति। एका माया तादृशी वर्तते, सा माया तत्रैव पराजिता भवति, अन्यत्र सर्वत्र मायायाः विजयः भवति, किन्तु एकं ब्रह्मस्वरूपं तादृशमस्ति यस्मात् स्वरूपात् सा माया पराजिता भवति। माया तत्र विजयं न प्राप्नोति, अन्यत्र सर्वत्र तस्याः विजयः भवति। परमात्मनः कृपा यस्मिन् वर्तते तत्र माया पराजिता भवति, नान्यथा तस्याः पराजयः बहु जटिलः अस्ति, क्लिष्टः अस्ति, कठिनः अस्ति इति प्रोक्तं वर्तते। तदनन्तरम् अग्रिमम् एकं बहु लघु विशेषणम् अस्ति, नित्यम्। इदं ब्रह्मस्वरूपम्, इदं ब्रह्मतत्त्वं कीदृशमस्ति? नित्यम्, सदा सर्वदा स्थितम्, सर्वेषु कालेषु, सर्वेषु देशेषु, सर्वेषु स्थानेषु, सर्वासु अवस्थासु, सर्वेषु प्रसंगेषु, सर्वासु योनिषु नित्यं तिष्ठति इदं ब्रह्मतत्त्वम् इति कृत्वा उक्तं। नित्यं, शाश्वतं, देशकालापरिच्छिन्नम् इदं तत्त्वम् अस्ति। अत्र एकः शब्दः ज्ञेयः अस्ति, अपरिच्छिन्नम्। ब्रह्मतत्त्वं कीदृशम् अस्ति? नित्यम् अस्ति। नित्यं नाम किम्? अपरिच्छिन्नम्। अपरिच्छिन्नं नाम किम्? अपरिच्छिन्न शब्दः अस्ति, पारिभाषिक शब्दः वर्तते दर्शन परम्परायाम्। अयं दार्शनिकः शब्दः अस्ति। एतस्य अर्थः भवति अमर्यादितम्। सीमा नास्ति, काचित् एका निर्धारिता सीमा नास्ति, निश्चिता सीमा नास्ति। यत् परब्रह्मणः स्थितिः एतावती वर्तते, एतस्मात् अग्रे तस्य ब्रह्मणः कार्यं नास्ति, इत्थं वक्तुं न शक्यते। इदम् इत्थम् अस्ति इति वक्तुं न शक्यते। अमर्यादितम् अस्ति, असीमितम् अस्ति, अभेद्यम् अस्ति। एवं प्रकारेण इदम् अपरिच्छिन्नं तत्त्वं वर्तते। अपरिच्छिन्नम् अर्थात् नित्यं। नित्यस्य ज्ञानाय एते सर्वेपि शब्दाः प्रयुक्ताः सन्ति। अतः इदं शाश्वत तत्त्वम् अस्ति, त्रिकालाबाधितं नित्यं। यथा त्रिकालाबाधितं सत्यं, तद्वत् त्रिकालाबाधितं नित्यं। नित्यं तत्त्वं नाम एकोऽपि कालः तादृशः नास्ति येन एकेन कालेन इदं नित्यं तत्त्वम् अपि बध्नातुं शक्यते, बध्नातुं न शक्यते। अर्थात् बन्धनं नास्ति। वयं सर्वेपि कालेन कालैः वा बद्धाः, किन्तु इदम् एकं ब्रह्मतत्त्वं तादृशमस्ति यत् तत्त्वं कदापि बन्धनं न प्राप्नोति। एतस्य बन्धनं नास्ति। किमर्थं बन्धनं नास्ति? नित्यम् अस्ति। कस्य बन्धनं भवति? यद् अनित्यम् अस्ति। अनित्यस्य बन्धनं भवति, नित्यस्य बन्धनं न भवति। अतः किमर्थम् अस्माभिः एतस्य ग्रन्थस्य आराधना क्रियते, उपासना क्रियते? कारणं वयं बद्धाः, एवं च अस्माकं लक्ष्यमस्ति मुक्तिः। मुक्ताः भवामः चेत् एव, यथा मन एव मनुष्याणां कारणं बन्धमोक्षयोः, बन्धनं विषयासक्तं निर्बन्धं त्विषयं स्मृतम् इति उक्तं, तद्वत् नित्यस्वरूपमस्ति। बन्धनात् तत्तत्त्वमेव मोचयितुं शक्नोति। तादृशी भगवच्चरणयोः प्रार्थनां विधाय कालावधिं दृष्ट्वा द्वाभ्यां श्लोकाभ्यां सत्रमिदमस्माभिः भगवच्चरणयोः समर्प्यते। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।